एकम् द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश इत्याज्यं गृहीत्वा ओम बृहत्सामक्षत्रवृत्वृष्टभौजशुभितमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन चकरेण रक्षा सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वमाभवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ सप्तते अग्ने समिधः सप्तजिह्वा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयो प्रणस्वा कृतेन स्वाहा मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृताय जातमग्निं कविगो सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः भज गतिमेलं भज ओम या फलिनीर्या फला पुष्पायाश्च पुष्पिणी बृहस्पति प्रचोतास्तानो मुञ्चन्वगो वासः जुम्बकाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् स्वाहा यज्ञेश्वर भगवान की वरुण भगवान की ओम वसोर्धारा ज्योतिर्मेधाराधतिदेवायेषाहूयते घृतस्य वा येन मेषाधारा मुष्मिल्लोके पिन्वमानोपतिष्ठत आज्येन न जुहोति तेजो वा आज्यन्ते तेजो वसोर्धारा तेजसैव स्मै तेजो वरुन्धे लोकमवै वसोर्धारा कामानेवावरुन्धे शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे दीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सोषा च मे सिदिरञ्च मे एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे द्वाविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्चापिजश्च क्रतुस्तसुवस्तमूर्धा जप्यश्च यस्ताञ्जायनस्ताञ्जस्तभुवनस्तभुवनस्ताधिपतिश्च स्वाहा पूर्णाहुतिमुत्तमाञ्जुहोति सर्वमेवाप्नोति अरोऽयं वै पूर्णाहुतिः अस्य
तस्यामेव प्रतिष्ठति पूर्णाहुति मुहूर्तः सुमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता बलसिद्धिरस्तु अदितेन्वमग्गुस्थाः अनुमतेन्वमग्गुस्थाः सरस्वतेन्वमग्गुस्थाः देवसवितः प्राचावीः ओमान्ते यज्ञेश्वराय नमः लमृथिवी तत्त्वात्मने प्रणीता स्वप आनीय पूर्णपात्रमादाय पुनः पूरयित्वा सदसीत्यभिमन्त्र्य ओम सदसि तन्मे भूया सर्वमति सर्वं मे भूया पूर्णमति पूर्णं मे भूया अक्षितमति मामे क्षेष्ठाः येन देवाः पवित्रेण आत्मानं पुनते तेन सहस्रधारेण पावमान्यः पुनन्दु मा प्राजापत्यं पवित्रमो शतोद्यामगं हिरण्मयमो तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनेते तहमा पुनातो सोमस्वस्या वरुणः समीच्या यमो राजा प्रमृणाभिपुनात्मा जातवेदामोर्जयन्त्या ओमान्ते यज्ञेश्वराय नमः लं पृथिवी तत्त्वात्मने गन्धं परिकल्पयामि नमः स्वाहा पुष्पं परिकल्पयामि नमः स्वाहा यं वायुतत्त्वात्मने धूपं परिकल्पयामि नमः स्वाहा यं वायुस्तत्त्वात्मने धूपं परिकल्पयामि नमः स्वाहा वम अमृततत्त्वात्मने अमृतोपहार नैवेद्यम् ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम सर्वतत्त्वात्मने ताम्बूलादि सर्वोपचार पूजा समर्पयामि नमः स्वाहा अथ प्रदक्षिणम् ओम स्वस्ति स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलं तेज आयुष्यं आरोग्यं देहि मे हव्यवाहन देहि मे हव्यवाहन ఓం నమ ఇతి బాజా ప్రదక్షిణ చేయాల్సి ఉంటుంది మిగతా అందరూ కూర్చోండి వారు మాత్రమే తిరుగుతారు దయచేసి వేరే భావించవద్దు अस्मान् विश्वानि देव भजुनानि विद्वान् योध्यस्मज्जुहुरानमेनो भूजिष्ठान्ते नम उक्तिं विधेम सकृत्ते अग्ने नमः द्विस्ते नमः चतुस्ते नमः पञ्चकृत्वस्ते नमः दशकृत्वस्ते नमः शतकृत्वस्ते नमः आसहस्रकृत्वस्ते नमः अपरिमितकृत्वस्ते नमः नमस्ते अस्तु मामाहि गोचेः नमस्ते गार्हपत्याय नमस्ते दक्षिणाग्नये नमः हवनीयाय महावेद्यै नमो नमः काण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेयाय नमो नमः यज्ञेशाच्युत गोविन्द माधवानन्त केशव कृष्ण विष्णो हृषीकेश वासुदेव नमोऽस्तु ते अनेन यस्य स्मृत्या च नामोक्त्या तव पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे हुताशनं मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशन यद्युनन्तु मया देव परिपूर्णं तस्तुते अनेन पूर्वसङ्कल्प बाजा पालंడి बाजा अनेन पूर्वसङ्कल्पानुसारेण कृता नदी वापीकूप तटाकादिषु अपां पूर्णता सिद्ध्यर्थं सुवृष्टि प्राप्त्यर्थम तथा च वरुणयागाक्षे शुभकर्मणि रक्षाबंधन पंचगव्य प्राशन अंकुरारोपण ऋत्विक्वरण पूर्वक अखंड दीपाराधनेन षोडश स्तंभ पूजनेन योगिनी मंडप वास्तु मंडप नवग्रह मंडप सर्वतोभद्र मंडल पूर्वक कलश स्थापन पूर्वक समिष्टि पूजनेन महान्यास पूर्वक शतरुद्राभिषेचनेन लक्ष बिल्वार्चनेन ऋष्यशृंग मृण्मय विग्रह स्थापन पूर्वक लक्ष वरुण जप लक्ष ऋष्यशृंग जप तर्पण पूर्वक चतुर्वेद वारुणानुवाक पूर्वक विराट पर्व पारायण विराट पर्व प्रवचन इंद्राग्जे स्तोत्र पारायण संपुटी विधानेन वर्ष पाशुपत हवन पूर्वक
మూలమంత్రహోమేన బలిప్రదాన పూర్ణాహుతిహోమేన మహదాశీర్వచన ఋష్యశృంగమృణ్మయ విగ్రహ నిమజ్జన పూర్వక యథాశక్తి పూర్ణాహుతిహోమేన భగవాన్ సర్వాత్మకః సర్వం శ్రీయజ్ఞేశ్వరార్పణమస్తు ప్రణవేన కుంభముత్థాప్య ఓం యజ్ఞేన యజ్ఞమజదంత దేవాస్తాని ధర్మాని ప్రథమాన్యాసన్నో దేహనాకం మహిమానః సజంతే యత్ర పూర్వే సాధ్యా సంతి దేవా ఆవాహనం న జానామి విసర్జనము పూజాంచైవ న జానామి క్షమ్యతాం పరమేశ్వర యజ్ఞేన యజ్ఞమజనంత దేవాః తాని ధర్మాని ప్రథమాన్యాసన్నో దేహనాకం మహిమానః సదంతే యత్ర పూర్వే సాధ్యా ఉయో వైతాం బ్రహ్మణో వేద అమృతేన తస్మై బ్రహ్మజ బ్రహ్మజ ఆయుకీర్తిం ప్రజాన్ దదో భాగదేవే నైవేన బ్రాహ్మణ ఋషయ ఉత్తరేత బ్రాహ్మణో వై సర్వదేవతాః సర్వాభిరేవైనం దేవతాభిరుచ్యతే